समर्पयामि। गुरवे सर्वलोकानां विषये भवभोगिनां हृदये सर्वविद्यानां दक्षिणामूर्तये नमः। आलयं करुणालयं नमामि भगवदशङ्करं लोकशङ्करं शङ्कराचार्यं केशवं बादरायणं सोत्रभाष्यकृतौ वन्दे भगवन्तो पुनः पुनः। सद्गुरु चरणारविंदाभ्यां नमः फलानि समर्पयामि। तथास्तु सच्चास्सन्तु यजमानस्य कामाः। शारदाचन्द्रमौलेश्वर देवतानुग्रह प्रसाद सिद्धिरस्तु। शारदाचन्द्रमौलेश्वरदेवतानुग्रहप्रसादसिद्धिरस्तु। ॐ ह्रीं क्रीं श्रीं स्वरूपानन्देन्द्र सरस्वती स्वामी मां मां पाहि मां मनोभावमानन्दमीवे कदा वेरेमि।